नमो भगवते वासुदेवाय। अथ चतुर्थस्कन्धः। अथ पञ्चमोऽध्यायः। मैत्रेय उवाच। भवो भवान्यो निधनं प्रजापते असल्कृताया अवगम्य नारदात् स्वपार्षदः सैन्यं च तद्दध्वरर्भूर्विदावृतं क्रोधमपारमादधे। क्रुद्धः सुदष्टोष्टपुटः स दुर्जडिर्जडां तडिद्वह्निसडोग्ररोचिषम् उत्कृत्य रुद्रसहसोत्थितो हसन् गम्भीरनादो विससर्जतां भुवि। तदा अधिकायस्तनूवा स्पृशदिवं सहस्रबाहुर्घनरुक्त्रिसूर्यदृक् कराळदंष्ट्रोज्ज्वलदग्निमूर्धजः कपालमाली विविधोद्युधायुधः। ता किं करोमि दिगृणन्दमाह बद्धाजलिं भगवान् भूतनाथः। दक्षं सयज्ञं जहिमद्भटानां त्वमग्रणीरुद्रबडांशको मे। आञ्जप्ते एव कूपितेन मन्युना स देवदेवं परिचक्रमे विभुम्। मेने तद आत्मानमसङ्गरं ससा महीयसां तादसहस्सहिष्णुम् अन्वीयमानस तु रुद्रपार्षदै भृशं नदद्भिर्व्यदनत्सुरैभवम् उद्यम्य शूलं जगदन्धकान्धकं सप्राद्रवद्घोषणभूषणाङ्घ्रिः अधर्त्विजो यजमानसदस्याः कगुभ्युदीच्यां प्रसमीक्ष्य रेणुं तमकिमेतत्कुद एतद्रज अभू दिदिद्विजा द्विजपत्न्यश्च दद्युः वातानवान्दीन हि सन्ति दस्य वः प्राचीनबर्हि जीवदिद्रोह्रदण्डः गावो न काल्यन्द इदं कुतो रजो लोक अधुना किं प्रलयाय कल्पते प्रसूतिमिश्रा स्त्रिय उद्विग्नचित्ता ऊर्जुर्विपाको व्यजिनश्रैजसस्य यत्पश्यन्तीनां दुहितॄणां प्रजेशः सुतां सतीमवदद्यादवनागाम् यस्त्वन्धकाले व्युक्तजडाकलापः स्वशूलस्यूचर्पितदिग्गजेन्द्रः विदत्य नृत्यत्युदितास्त्रदोर्ध्वजा उच्चाटहासस्तनयिग्नुभिदन्नगिग् अमर्शयित्वा तमसस्य तेजसं मन्यप्लुदं दुर्विशहं मृद्गुडय्या कराळदंष्ट्राभिरुदस्तभागणं स्यात् स्वस्ति किं कोपयदो विधातुः बह्वेवमुद्विग्नदृशाच्यमाने जनेन दक्षस्य मुहुर्महात्मनः उल्पेतुरुल्पादतमासहस्रशो भयावकादिविभूमौ च पर्यक् तावत् स रुद्रानुचरैर्मखो महान् नानायुधैर्वामनकैरुदायुधैः पिङ्गैः पिशङ्गैर्मकरोदराननैः पर्याद्रवद्भिर्विदुरान्वरुध्यताम् केचिद्भवञ्चु प्राग्वंशं पत्नीशालां तथा परे सदा आग्निद्रशालां च तद्विकारं महानसं रुरुज्जुर्यज्ञपात्राणि तदैकेऽग्निननाशयन् कुण्डेष्वमूत्रयन् केचित् बिभिदुर्वेदमेखलाः अभानन्दमुनीनन्य एके पत्नीरदर्जयन् अपरे जगृहुर्देवान् प्रत्यासन्नान् पलायितान् भृगुं बबन्धमणिमान् वीरभद्रप्रजापतिं चण्डीशभूषणं देवं भगं नन्दीश्वर अग्रहैत् सर्व एव ऋत्विजो दृष्ट्वा सदस्या सदिवौकसः तैरर्ध्यमाना सुभृशं गावर्भिर्नैगदा द्रवन् जुह्वदश्रुवहस्तस्य श्मश्रूणि भगवान्
भगवान् बभः भृगोर्लुल्लुञ्जे सदसि य अहः श्मश्रुदर्शयन् भगस्य नेत्रे भगवान् पातितस्य रुषा भुवि उज्जकारः सदस्थ अक्ष्णायश्च पन्दमसूसुजयत् पुष्णश्चापादयन् दत्तान् कालिङ्गस्य यथा बलकां शप्यमाने गिरिमणि य अहः सन्दर्शयन् ददकाम् आक्रम्योरसि दक्षस्य शिददारेण हेदिनां छिन्नन्नपि दुर्धर्तुं न शक्नोति त्रयम्बकस्तदा शस्त्रैरस्त्रान्वितैरेव अनिर्भिन्नत्वकं हरः विस्मयं परमापन्नो दध्यौ पशुपतिश्चिरं दृष्ट्वा संज्ञप्पनं योगं पशूनां सपदिर्मखे यजमानपशोकस्य कायातेनाहरञ्जिरः साधुपादस्तदा तेषां कर्म तत्तस्य शंसतां भूतप्रेतपिशाचानाम् अन्येषां तद्विपर्ययः जुहावैतच्चिरस्तस्मिन् दक्षिणाज्ञामवर्षितः तद्देव यजनं दग्ध्वा प्रादिष्टद्गुह्यकालयम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्स्कन्धे दक्षयज्ञविध्वंसो नाम पञ्चम अध्यायः सर्वज्ञगोविन्द नाम सङ्कीर्तनं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते।